नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजा युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृश्यो पातु शीतिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ सवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शीतकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमवलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्ज स्पृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशीमरुतकुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येषु राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वधर्माविरोधकः तुष्टोरुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकाल कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिंश्रुदयितः त्रयोदशी तिथिप्रियः तिथ्यात्मकस्थितिगणो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दिनपति प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः प्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देव सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मन्त्र्यो भक्तिमान् यः स्वयं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिते वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदास्तवमिमं पठे पूजयेद्यः शनिं भक्त्या शमिपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधयान्यग्रहाणां च यः पठे तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरस्तवमिमं पठे
पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तोत्रं निशम्य पार्थस्य प्रत्यक्षो अभूत शनैश्चरः। दत्त्वा राज्ञे वरं कामं शनिश्चान्तर्दधे तदा। इति श्रीभविष्यत्पुराणे शनैश्चरस्तवराजः समाप्तः।